परतत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम् वीरेशं तं नमाम्यहम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। यतविद्याविलासेन भूतभौतिकसृष्टयः तन्नोमि परमात्मानं सच्चिदानन्दविग्रहम् अधिगतभिदा पूर्वाचार्यानुपेत्य सहस्रधा सरिदिव महीभेदान् सम्प्राप्य शौरिपदोद्गता जयति भगवत्पाद श्रीमन्मुखाम्बुजनिर्गता जननहरणी सूक्तिर्ब्रह्माद्वयैकपरायणा। भवतु अयं श्लोकः प्रार्थना श्लोकः अत्रैव आदौ वर्तते सिद्धान्तलेशसङ्ग्रहे। यथा शौरिपदोद्गता गंगा नदी महीभेदान् प्रदेशविशेषान् सम्प्राप्य अनेकधा भूता एवमेव भगवत्पाद श्रीमन्मुखाम्बुज निर्गता भगवत्पाद मुखात् मुखारविन्दात् आगता इयं वाणी या वर्तते सा जयति सापि ऋषिभेदान् पूर्वाचार्यान् सम्प्राप्य अधिगतभिदा भेदं प्राप्तवती सा वाणी। एवञ्च यद्यपि आचार्यभेदेन अत्र सिद्धान्तेषु भेदः तत्र तत्र दृश्यते तथापि मुख्यसिद्धान्तः मूलसिद्धान्तः यः वर्तते अद्वैतम् इति अद्वितीयं ब्रह्म मिथ्या जगत् इति नाम ब्रह्म सत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः इति विषये तावत् केषामपि नास्ति विवादः। केवलं मायामये प्रपञ्चे एव तत्र आचार्यभेदात् भेदः तत्रापि शिष्यबुद्धिवैषद्यायैव तत्र बहुत्वम् आगतम् इति अस्माभिः ह्यः चिन्तितम् अल्पं भवतु। तत्र तृतीयपरिच्छेदे इदानीं प्रवेशं कुर्मः। तृतीयपरिच्छेदे एव खलु तृतीयचतुर्थपरिच्छेदयोः तथैव भवतु। तत्र ब्रह्मसूत्रेषु अध्यायचतुष्टयं वर्तते। समन्वयाध्यायः एवं अविरोधाध्यायः साधनाध्यायः फलाध्यायः इति। एवमेव अत्रापि परिच्छेदचतुष्टयं वर्तते। प्रथमपरिच्छेदे समन्वयः कृतः नाम समन्वयविषयकः विचारः जातः। द्वितीयपरिच्छेदे अविरोधः प्रत्यक्षादिभिः अविरोधः प्रतिपादितः। इदानीं तृतीयपरिच्छेदे साधनविचारः क्रियते। ज्ञानसाधनानि कानि सन्ति इत्यस्मिन् विषये एव विचारः चलति। एवं चतुर्थे पादे फलविषयकः विचारः भवतु। सद्यः ब्रह्मज्ञानसाधनविषये विचारं किञ्चित् कुर्मः। भवतु तृतीयपरिच्छेदः। ननु कथं विद्यैव ब्रह्मप्राप्तिः यावता कर्मणामपि तत्प्राप्तिहेतुत्वं स्मर्यते तत्प्राप्तिहेतुर्विज्ञानं कर्म चोक्तं महामुने इति। भवतु इदानीं साधनविषयकः विचारः इत्युक्तौ ब्रह्मज्ञानप्रभृति सर्वमपि साधनमेव खलु। इदानीम् अस्माकं परमपुरुषार्थः कः इत्युक्तौ मोक्षः परमपुरुषार्थः। मोक्षसाधनं ब्रह्मज्ञानमपि साधनमेव। एवञ्च तत्रैव प्रथमतः विचारः क्रियते ज्ञानमेव मोक्षसाधनं वा ज्ञानवत् कर्म अपि मोक्षसाधनं वा इति। यतः अत्र इतोपि एकं द्रष्टव्यं। अप्रसङ्गादागतं किमपि न भवति अस्मिन् ग्रन्थे। सर्वमपि प्रसङ्गादेव आगच्छति।
गते परिच्छेद समाप्तौ अन्तिमं वाक्यमेवं वर्तते तस्मात् अचेतनस्य प्रपञ्चस्य मिथ्यात्वात् चेतनप्रपञ्चस्य ब्रह्माभेदाच्च न वेदान्तानाम् अद्वितीये ब्रह्मणि विद्यैकप्राप्ये समन्वयस्य कश्चिद् विरोधः अविरोधाध्यायः अविरोधपरिच्छेदः इति उक्तं खलु द्वितीयपरिच्छेदः तत्र किमुक्तं विद्यैकप्राप्ये ब्रह्मणि वेदान्तानां समन्वयः इत्यस्मिन् विषये विरोधः नास्ति इति अविरोधः प्रतिपादितः तत्र एकः अंशः उक्तः विद्यैकप्राप्यं ब्रह्म इति तत्र इदानीं संशयः क्रियते कथं ब्रह्मणः विद्यैकप्राप्यत्वं कर्मणामपि ब्रह्मप्राप्तिहेतुत्वं श्रूयते खलु मोक्षप्राप्तिहेतुत्वं तत्प्राप्तिहेतुः विज्ञानं ज्ञानं भवतु कर्म च उक्तं कर्मापि तत्प्राप्तिहेतु विज्ञानं तत्प्राप्तिहेतुः यथा ज्ञानं ब्रह्मप्राप्तिहेतुः तथैव कर्मापि ब्रह्मप्राप्तिहेतुः हे महामुने इति श्रूयते खलु विष्णुपुराणे इति संशये सति तत्र उच्यते सत्यं नान्यः पन्था विद्यते यनाय इति श्रुतेः नित्यसिद्ध ब्रह्मावाप्तौ कंठगत विस्मृत कनकमाला कनकमाला वाप्ति तुल्यायां विद्यातिरिक्त साधनत्वस्य असंभवाच्च ब्रह्मावाप्तौ परंपरया कर्मापेक्ष मात्र परा तादृशी स्मृतिः इति तत्र सत्यम् इति समाधानम् आरब्धं सत्यं नाम सत्यं कर्मापि हेतुः इति न सत्यं श्रूयते तथापि ज्ञानवत् कर्मापि न साक्षात् ब्रह्म प्राप्ति हेतुः अपि तु परंपरया कुतः एवमर्थः वक्तव्यः इत्युक्तौ विष्णुपुराणम् इति स्मृतिः अत्र नान्यः पन्था विद्यते यनाय इति श्रुतिः श्रुतिस्मृत्योर्विरोधे श्रुतिरेव ग्राह्या भवति किञ्च नान्यः पन्था विद्यते यनाय इत्यत्र किमुच्यते अन्यः ब्रह्मज्ञानातिरिक्तः पन्थाः मार्गः न विद्यते नास्त्येव नाम ब्रह्मज्ञानातिरिक्तं मोक्षसाधनं नास्ति इति साक्षात् श्रुत्या उच्यते अतः श्रुतिबलात् स्मृतेः अन्यार्थता वक्तव्या अन्यार्थता का इत्युक्तौ विज्ञानं नाम ब्रह्मज्ञानं साक्षात् ब्रह्मप्राप्तिसाधनं कर्म तु परंपरया इति तदेव इतोपि तत्र लौकिकी युक्तिः अपरा वर्तते कंठगत विस्मृत कनकमाला वाप्ति तुल्यायाम् इति इयं बलवती युक्तिः अत्र कः अभिप्रायः इत्युक्तौ तत्र संक्षेपतः वदामि इदानीं काचन स्त्री वर्तते तस्याः भर्ता आगत्य सुवर्णमालां ददाति स्थापयतु अन्यस्य वर्तते इदं ममापि नास्ति अनन्तरं सायङ्काले दातव्यं सायङ्कालम् आगत्य स्वीकरिष्यामि इति वदति सा किं करोति कुत्रचित् अन्यत्र स्थापनं कुतः इति कण्ठे बध्नाति सुवर्णमालां तदनन्तरं सर्वं कर्मादिकं सर्वं समाप्य तदा आलोचयति भर्त्रा सुवर्णमाला दत्ता खलु मया कुत्र स्थापिता सा इति बहु चिन्तयति सा स्त्री बहु चिन्ताम् अनुभवति तदा भर्ता आगत्य वदति कुतः एवं चिन्तयन्ती असि इत्युक्तौ एवं माला दत्ता माला विस्मृता कुत्रापि स्थापिता कुत्र अस्ति तव कण्ठे सुवर्णं तव कण्ठे एव वर्तते अन्यत्र कुत्रापि नास्ति इदानीं प्राप्तामेव कनकमालां कण्ठगताम् अप्राप्तामिव प्राप्नोति सा प्राप्तस्यैव पुनः प्राप्तिः यदा तदा तु ज्ञानमेव तत्र साधनं खलु अप्राप्तस्य प्राप्तिः इदानीम् एतावत्पर्यन्तं मन्निकटे सुवर्णमाला इव नास्ति चेत् किं कर्तव्यम् आपणं गत्वा नूतनां सुवर्णमालां आनीय स्थापनीयं भवति किन्तु अत्र तथा नास्ति वर्तते किन्तु विस्मृतं नाम अप्राप्तत्वभ्रमः प्राप्तस्यैव अप्राप्तत्वभ्रमः यदा भवति तदा भ्रमनिवृत्तिमात्रम् अपेक्षते भ्रमनिवृत्तिश्च ज्ञानमात्रसाध्या ज्ञानेनैव भ्रमनिवृत्तिर्भवति न अन्येन साधनेन एवं प्रकृतेऽपि अस्माकं वास्तवं स्वरूपं किं ब्रह्मैव अस्माकं वास्तवं स्वरूपं ब्रह्म चेत् अहं न ब्रह्म इति यः भ्रमः स
तादृशभ्रमनिवृत्तौ स्वतः सिद्धस्य ब्रह्मस्वरूपस्य प्राप्तिः स्वयमेव भवति। अतः अत्र भ्रमनिवृत्त्यर्थं ज्ञानमेव अपेक्षते, ज्ञानातिरिक्तसाधनस्य अपेक्षा नास्ति। युक्तिः अवगता खलु? एवञ्च अनया युक्त्या उक्तश्रुत्या च विष्णुपुराणवाक्यस्य कः अर्थः वक्तव्यः? परम्परया कर्म मुक्तिसाधनं, ज्ञानं तु साक्षादेव मुक्तिसाधनम्। एवञ्च ब्रह्मप्राप्तिः विद्यैकसाध्या। स अवगतं, ब्रह्म विद्यैकसाध्यं, विद्यैकप्राप्यं ब्रह्म इति वक्तव्यं भवतु। इदानीम् अत्र सन्देह्यते, परम्परया कर्मणां मुक्तिसाधनत्वम् उक्तं खलु, त्वतर्हि कर्मणाम् उपयोगः नाम कुत्र, कस्मिन् अंशे कर्मणाम् उपयोगो वर्तते इति। अत्र भामती मतानुवर्तिनः आहुः तमेतं वेदानुवचनेन ब्राह्मणा विविदिशन्ति यज्ञेन दानेन तपसा अनाशकेन इति श्रुतेः। विद्यासम्पादनद्वारा ब्रह्मावाप्तौ उपायभूतायां विविदिषायाम् उपयोगः भवतु। इदानीम् अत्र अस्माकं कश्चन क्रमः भवति। इदानीं भाष्यं पठितं खलु भवद्भिः, तत्र एकः क्रमः उक्तः, साधनचतुष्टये सम्पत्तिः। भामत्यां तत्र क्रमः अपि प्रतिपादितः। प्रथमतः नित्यानित्यवस्तुविवेकः, किञ्चित् नित्यं किञ्चित् अनित्यं, नाम दृश्यमानमिदं सर्वम् अनित्यम्, अस्य अधिष्ठानं नित्यम् इति नित्यानित्यवस्तुविवेकः प्रथमतः भवेत्। तदनन्तरम् अनित्ये वस्तुनि वैराग्यम् आगच्छति। इदमेव वैराग्यं किमुच्यते? इहामुत्रार्थफलभोगविरागः। प्रथमतः नित्यानित्यवस्तुविवेकः, तदनन्तरम् इहामुत्रार्थफलभोगविरागः। मम किमपि मास्तु, कीदृशमपि फलं मम मास्तु इति इहामुत्रार्थफलभोगविरागः। तदनन्तरं क्रमात् शमदमादिसाधनसम्पत्तिः, अन्ते मुमुक्षुत्वम् इति साधनचतुष्टयसम्पत्त्यनन्तरमेव ब्रह्मजिज्ञासायाम् अधिकारः इति, नाम ब्रह्मविचारे अधिकारः इति तत्र निरूपितः भवतु। मुमुक्षा नाम का इत्युक्तौ विमोक्षणेच्छा, मम मुक्तिः विमुक्तिर्भवतु इति इच्छा। विमुक्तिर्भवतु इति इच्छानन्तरं, नाम बन्धविमुक्तिः मे भवतु इति इच्छानन्तरं ब्रह्मज्ञानेन बन्धनिवृत्तिर्भवति इति ज्ञाने सति भवतु मम ब्रह्मज्ञानं भवतु इति इच्छा उदेति, तदेव ब्रह्मजिज्ञासा इत्युच्यते। अवगतं? नाम ब्रह्मविषयकज्ञानं मे भवतु इति ब्रह्मविषयकजिज्ञासा या भवति, सा ब्रह्मजिज्ञासा ब्रह्मज्ञानार्थम् उपयुज्यते। आं वा न वा? इदानीं भोजनं कर्तव्यं चेत् मम किम् अपेक्षितं? भोजनेच्छा अपेक्षते खलु, भोक्तुम् इच्छा, बुभुक्षा वर्तते चेदेव अहं भोजनं कर्तुं गच्छामि। एवं ब्रह्मज्ञाने इच्छा वर्तते चेदेव ब्रह्मज्ञानप्राप्त्यर्थं श्रवणादिकं करोमि। एवञ्च ब्रह्मज्ञानावाप्तौ उपयुज्यते ब्रह्मजिज्ञासा, ब्रह्मज्ञानेच्छा, तदेव विविदिषा इत्यपि उच्यते। वेदितुम् इच्छा विविदिषा। एवञ्च एतादृश विविदिषा सिद्ध्यर्थं कर्मणाम् अपेक्षा वर्तते इति भामती मतानुवर्तिनः वदन्ति। किं वदन्ति? कर्मभिः किं भवति इत्युक्तौ विविदिषा, ब्रह्मजिज्ञासा उत्पद्यते। ब्रह्मजिज्ञासा च ब्रह्मज्ञानोत्पत्तौ उपयुज्यते। एवञ्च ब्रह्मज्ञानोत्पत्तौ उपयुज्यमाना या विविदिषा, तदर्थत्वं कर्मणाम् इति, कर्मणां परम्परया ब्रह्मज्ञाने, ब्रह्मज्ञानद्वारा मोक्षे विनियोगः इति। अयं विषयः अवगतः? अवगतो वा? कुत्रापि शङ्का वर्तते चेत् पृच्छतु साक्षात्, निर्बन्धो नास्ति। इदानीमेव प्रष्टव्यं तदानीमेव इति नास्ति, शङ्का आगच्छति चेत् पृच्छतु भवतु। भामती मतानुवर्तिनः किं तत्र श्रुतिवाक्यमपि वर्तते, तमेतं वेदानुवचनेन ब्राह्मणा विविदिशन्ति। वेदानुवचनेन, यज्ञेन दानेन, तपसा अनाशकेन, नाम कर्मभिः इति। कर्मभिः ब्राह्मणाः किं कुर्वन्ति? विविदिशन्ति। विविदिशन्ति इत्यनेन किं ज्ञायते? विविदिषा ज्ञायते। एवञ्च
विविदिषायां कर्मणाम् उपयोगः इति ज्ञायते। इति श्रुतेः विद्यासम्पादनद्वारा ब्रह्मावाप्तौ उपायभूतायां विविदिषायाम् उपयोगः। ननु इष्यमाणायां विद्यायाम् उपयोगः किं न स्यात्? न स्यात् प्रतीयार्थस्य प्राधान्यात्। भवतु अत्र क्वचित् जिज्ञासा भवति, अग्रेपि आगच्छति। भवतु इदानीं विविदिषन्ति इत्युक्तं खलु। विविदिषा नाम किमुक्तं? ज्ञातुम् इच्छा, वेदितुम् इच्छा, नाम ब्रह्मज्ञानविषयिणी इच्छा। तादृश इच्छायां कर्मणाम् उपयोगः नाम विद्यासाधनत्वं कर्म, विद्यासाधनत्वं न विद्याविषयक इच्छासाधनत्वं कर्मणाम् इत्युक्तम्। भवतु ब्रह्मविद्याविषयक इच्छासाधनत्वं कुतः? इष्यमाणा या ब्रह्मविद्या तत्साधनत्वमेव कर्मणाम् अस्तु इति शङ्कायां तत्र उच्यते। इदानीं विविदिषा इत्यत्र सन्नन्तः प्रयोगः। सन्नन्तप्रयोगे सन् प्रत्ययस्य अर्थः भवति इच्छा, प्रकृत्यर्थः विद्या भवति। इदानीं प्रकृतिप्रत्ययार्थयोर्मध्ये प्रत्ययार्थस्य प्राधान्यता भवति। एवञ्च प्रत्ययार्थस्यैव अन्यत्र अन्यत्र अन्वीयते, नाम तस्यैव अन्यत्र अन्वयः भवति। नाम एवं पश्यतु, यज्ञेन दानेन तपसा अनाशकेन इति तृतीया श्रूयते खलु। तृतीया साधनत्वम् अवगम्यते। साधनत्वं कुत्र अन्वेति? इच्छायां वा इष्यमाणायां विद्यायां वा इति चेत् विद्या प्रकृत्यर्थः, इच्छा सन्प्रत्ययार्थः। सन्प्रत्ययार्थस्यैव प्रकृत्यर्थापेक्षया प्राधान्यात् इच्छायामेव तृतीयार्थसाधनत्वम् अन्वेति। एवञ्च ब्रह्मविद्याविषयिणी या इच्छा तत्साधनत्वमेव कर्मणाम् इत्येव युक्तम् इति भामतीपक्षगाणाम् अभिप्रायः। ननु इष्यमाणायां विद्यायाम् उपयोगः किं न स्यात्? न स्यात् प्रत्ययार्थस्य प्राधान्यात्। विद्यासंयोग पृच्छतु। भवान् यत् उक्तवान् खलु, पूर्वं तदेव एकवारम् उच्यते चेत् तत्र किञ्चित् संशयः अस्ति, सम्यक् न अवगतम्। इदानीं यदुक्तं तदेकवारं वदामि। भवतु इदानीं अत्र श्रुतिवाक्यं किमस्ति? तमेतं तमेतं नाम आत्मानं ब्राह्मणा विविदिषन्ति, ज्ञातुम् इच्छन्ति, यज्ञेन दानेन तपसा अनाशकेन वेदानुवचनेन इति। नाम कर्मभिः आत्मानं ज्ञातुम् इच्छन्ति इति वर्तते। वाक्यं किमस्ति? कर्मभिः आत्मानं ज्ञातुम् इच्छन्ति इति। अत्र आत्मानं ज्ञातुम् इच्छन्ति इत्यत्र अंशद्वयं वर्तते, ज्ञानम् इच्छा च इति। इदानीं कर्मभिः ज्ञातुमिच्छन्ति इत्यत्र कर्मभिः ज्ञानमुत्पद्यते इति वा अर्थः, कर्मभिः इच्छा उत्पद्यते इति वा अर्थः। तृतीया साधनत्वम् उच्यते। साधनत्वं कुत्र अन्वेति? ज्ञाने अन्वेति वा ज्ञानविषयक इच्छायाम् अन्वेति वा इति शङ्का। तत्र केचन वदन्ति इष्यमाणे एव साधनत्वस्य अन्वयो भवतु, नाम कर्मभिः ब्रह्मज्ञानं मे उत्पद्यताम् इति इच्छया कर्म करोति। एवञ्च कर्मभिः किमुत्पद्यते? ज्ञानमुत्पद्यते, ज्ञानविषयिणी इच्छा न उत्पद्यते इति केचन वदन्ति। तत्र भामतीकाराः, भामतीमतानुवर्तिनः किं वदन्ति इत्युक्तौ प्रकृतिप्रत्ययार्थयोर्मध्ये प्रत्ययार्थः प्रधानः भवति। इदानीं विविदिषन्ति इत्यत्र विविदिषा इति रूपं, मूलरूपं स्वीकरोतु। विविदिषा इत्यत्र सन्प्रत्ययार्थः इच्छा। तत्र विदधातोः प्रकृतेः अर्थः ज्ञानं। प्रकृतेः विदधातोः अर्थः यद् ज्ञानं वर्तते तदपेक्षया प्रधानं किं भवति? प्रत्ययार्थः। शब्दमर्यादा एवं भवति, प्रत्ययार्थस्यैव प्राधान्यता भवति, नाम साधारण्येन। एवञ्च ज्ञानापेक्षया अत्र इच्छायाः प्राधान्यं वर्तते, यतः प्रत्ययार्थत्वात्, सन्प्रत्ययस्य अर्थः इति कृत्वा। एवञ्च कर्मभिः
नाम यज्ञेन दानेन इत्यत्र तृतीयार्थसाधनत्वं प्रधानभूतायाम् इच्छायाम् अन्वेति न तु ज्ञाने प्रकृत्यर्थे ज्ञाने न अन्वेति इति। एवञ्च अन्ततो गत्वा अर्थः कः लभ्यते वेदवाक्यात् अनेन वाक्यात् अस्माद् वाक्यात् कः अर्थः लभ्यते इत्युक्तौ कर्मभिः ब्रह्मज्ञानेच्छा उत्पद्यते इति। कर्मभिः किम् उत्पद्यते? ब्रह्मज्ञानेच्छा उत्पद्यते। ब्रह्मज्ञानेच्छया अयं श्रवणादिकं कर्तुम् उत्साहं दर्शयिष्यति। तदनन्तरं श्रवणादिकं कृत्वा ब्रह्मज्ञानं प्राप्नोति, ब्रह्मज्ञानद्वारा मुक्तिर्भवति इति विविदिषाद्वारा मुक्तौ उपयोगः वर्तते कर्मणाम् इति एतेषाम् अभिप्रायः। अयं विषयः अवगतो वा? सन्देहः? इदानीं तत्र भाष्यवाक्यमपि प्रधानम् अत्र प्रमाणम् अस्ति इति दर्शयन्ति। एतैः तृतीयाध्यायस्य शङ्कराचार्यैः एकत्र इदं वाक्यं वर्तते, आग्नीन्धनाद्यधिकरणम् इति वर्तते एकम् अधिकरणं। तत्र विद्यासंयोगात् प्रत्यासन्नानि विद्यासाधनानि शमदमादीनि विविदिषासंयोगात् तु बाह्यतराणि यज्ञादीनि इति। विद्यासंयोगात्, संयोगो नाम सम्बन्धः इति अर्थः प्रकृते। संयोगः इत्युक्तौ घटपटसंयोगः हस्तद्वयसंयोगः इव संयोगो न, अपि तु सम्बन्धमात्रम्। शमदमादीनि विद्यासाधनानि कर्माण्यपि विद्यासाधनानि, नाम कर्माणि यथा विद्यासाधनानि तथा शमदमादीन्यपि विद्यासाधनान्येव, किन्तु तत्र किञ्चित् वैलक्षण्यं वर्तते। शमदमादीनां साक्षात् विद्यासम्बन्धात् शमदमादिकम् आन्तरङ्गिकम् इत्युच्यते। कर्माणि तु विविदिषा संयुक्तानि, नाम विविदिषा सम्बद्धानि, विविदिषा सम्बद्धत्वाच्च एते बाह्यतराणि कर्माणि। अवगतं? यद्यपि उभयोरपि वर्तते ब्रह्मज्ञानसाधनत्वं शमादीनां कर्मणां, तथापि शमादीनां ब्रह्मज्ञानसम्बन्धात् आन्तरङ्गिकत्वं, कर्मणां विविदिषा संयोगात् ब्रह्मज्ञानेच्छा सम्बन्धात् बाह्यतरत्वम् इति कुत्र उक्तं? भाष्ये उक्तम्। अनेनापि ज्ञायते कर्मणां विविदिषा हेतुत्वं, नाम ब्रह्मज्ञानेच्छा हेतुत्वं, न तु ज्ञानहेतुत्वम् इति सर्वापेक्षाधिकरणम्, आग्नीन्धनाद्यपेक्षा नास्ति, सर्वापेक्षाधिकरणभाष्ये उक्तमिदं। तदनन्तर अधिकरणं ननु विविदिषार्थं यज्ञाद्यनुष्ठातुः वेदनगोचर इच्छावत्वे विविदिषायाः सिद्धत्वेन तदभावे वेदनोपाय विविदिषायां कामना संभवेन च विविदिषार्थं यज्ञाद्यनुष्ठाना योगात् न यज्ञादीनां विविदिषायां विनियोगः युक्तः इति चेत् भवतु अत्र महान् सन्देहः। उभयतस्पाशारज्जुः इत्युच्यते खलु, नाम उभयतस्पाशारज्जुः एवं गृह्यते चेदपि तस्य पाशः भवति, एवं गृह्यते चेदपि पाशः भवति, मृतिर्भवति। तथा उभयतस्पाशारज्जुः इति वदन्ति। उभयथापि दोषः इति। किम् इत्युक्तौ कर्माणि विविदिषाजनकानि इति यदि अङ्गीक्रियते तर्हि कः क्लेशः स्यात्? भवतु किमस्ति अत्र? अत्र इदानीं शङ्का आगता, महती शङ्का इयं। किमस्ति इत्युक्तौ इदानीं कश्चन ज्योतिष्टोमयागं करोति। कुतः करोति ज्योतिष्टोमयागम् इत्युक्तौ ज्योतिष्टोमयागस्य यत् फलं वर्तते स्वर्गः इति, स्वर्गे तस्य इच्छा वर्तते। स्वर्गेच्छया सः स्वर्गसाधनभूतं ज्योतिष्टोमयागं करोति। यदि तस्य स्वर्गेच्छा एव नास्ति तर्हि ज्योतिष्टोमयागं न करोति खलु, नैव करोति। अन्यस्य यस्य पशुकामना वर्तते सः चित्रायागं करोति। यस्य वृष्टिकामः यश्च वृष्टिकामः वर्तते सः तद्वर्तते खलु कारीरेष्टिं करोति इति फलेच्छया तत्साधनेषु पुरुषः प्रवर्तते इति लोके दृष्टम्।
इदानीं तद्वद् अत्र शङ्का। इदानीं ब्रह्मज्ञानं यद्वर्तते फलं परम्परया फलं किं कर्मणां परम्परया किं फलं ब्रह्मज्ञानं फलम्। इदानीं ब्रह्मज्ञाने अस्य इच्छा वर्तते वा न वा? यदि ब्रह्मज्ञाने इच्छा वर्तते तर्हि ब्रह्मज्ञाने इच्छा नाम विविदिषा। विविदिषा सिद्धा इति कृत्वा विविदिषा सिद्ध्यर्थं कर्माणि न कर्तव्यानि। सिद्धस्यैव साधनार्थं पुनः कर्म न करोति खलु। इदानीं पशुसम्पत्तिः बहु अधिकं वर्तते मम, पुनः पशुसम्पत्त्यर्थं यागं न करोमि। पशुसम्पत्तिर्नास्ति चेत् पशुकामनया यागं करोमि। यदि मम विद्याविषयिणी इच्छा पूर्वमेव सिद्धा तर्हि विविदिषा उत्पत्त्यर्थं कर्म करोमि इति वक्तुं न शक्यते। भवतु तर्हि विविदिषा एतावत्पर्यन्तं न सिद्धा। असिद्धा या विविदिषा तत् साधनार्थं कर्माणि करोति इति वक्तुं शक्यते वा इति चेत् यदि विद्यायां तस्य इच्छा नास्ति तर्हि परम्परया विद्याप्रापकेषु कर्मसु प्रवृत्तिरेव न भवति। सत्यं यथा ज्योतिष्टोमयागे स्वर्गे इच्छा नास्ति चेत् ज्योतिष्टोमयागे यथा न प्रवर्तते तथा विद्यायाम् इच्छा नास्ति चेत् परम्परया विद्यासाधनभूतेषु कर्मसु साधनभूतासु कर्मसु न प्रवर्तते इति। अयं विषयः अवगतः। किञ्चिदिव तत्र इदं स्थापनीयं। यदि विद्यायाम् इच्छा वर्तते तर्हि विविदिषा सिद्धा इति कृत्वा विविदिषार्थं कर्म कर्तव्यम् इति वक्तुं न शक्यते। यदि विद्यायाम् इच्छा नास्ति तर्हि परम्परया विद्याप्राप्ति हेतुभूतासु कर्मसु प्रवृत्तिः न भवति इति। अवगतम्? इति उभयतस्पाशारज्जुः इति आगतं। तदेव पश्यतु। ननु विविदिषार्थं यज्ञाद्यनुष्ठातुः विविदिषार्थं यः यज्ञाद्यनुष्ठानं करोति तस्य वेदनगोचर इच्छावत्वे, वेदनं नाम ज्ञानं, वेदनगोचर इच्छावत्वे विविदिषायाः सिद्धत्वेन इति काम। तदभावे नाम वेदनगोचर इच्छाभावे वेदनोपाय विविदिषायां कामना संभवेन च विविदिषार्थं यज्ञाद्यनुष्ठान अयोगात्। विविदिषार्थं यज्ञाद्यनुष्ठानं करोति इति पक्षः एव असङ्गतः इति न यज्ञादीनां विविदिषायां विनियोगः युक्तः। एवञ्च विविदिषायां कर्मणां विनियोगः इति न वक्तव्यम्। अन्यत्र कुत्रापि विनियोगः वक्तव्यः इति चेत् न। अत्र समाधानं यद्वर्तते तत् पूर्वं प्रथमतः वदामि, तदनन्तरं पठामः। अत्र किमस्ति, इच्छा द्विविधा भवति। एका प्रवृत्तिपर्यन्ता रुचिः, अपरा तु इच्छा मात्रम्, उत्कटेच्छा इति वर्तते। उत्कटेच्छा प्रवृत्तिपर्यन्ता रुचिः। इदानीं बहूनां भवति किमिति, ग्राड्युयेट् कृत्वा नाम कथञ्चित् नाम गोल्ड् मेडल् स्वीकर्तव्यं यूनिवर्सिटी मध्ये इति इच्छा सर्वेषां भवति। किन्तु सर्वे प्रयत्नं कुर्वन्ति वा? तत्र गोल्ड् मेडल् स्वीकर्तव्यम् इति इच्छा सर्वेषां वर्तते, किन्तु तत् साधनेषु प्रवृत्तिपर्यन्ता रुचिः नाम पठनादिषु प्रवृत्तिपर्यन्ता रुचिः सर्वेषां न भवति, केषाञ्चिदेव भवति खलु। अतः इच्छा द्विविधा। एका उत्कटेच्छा, फलविषयिणी उत्कटेच्छा, अपरा प्रवृत्तिपर्यन्ता रुचिः। तत् साधनेषु प्रवृत्तिपर्यन्ता रुचिः अपरा। इदानीं तत्र उदाहरणान्तरमपि लोके दृश्यते एवं। कस्यचित् किं जातं, धातुवैषम्यवशात् उदरे रोगः आगतः। रोगवशात् तस्य अन्नं भोक्तुं न शक्नोति, तथा सञ्जातम् अन्नं त्यक्तवान् सः बहुकालात्। अन्नत्यागात् सः कृशः सञ्जातः, अतीव कृशः। एवञ्च कार्ष्यनिवृत्त्यर्थम् आरोग्यसिद्ध्यर्थम् अन्नभक्षणे इच्छा वर्तते, तस्य उत्कटे इच्छा वर्तते अन्ने, किन्तु प्रवृत्तिपर्यन्ता रुचिः न भवति। तस्य अन्तः धातुवैषम्यं वर्तते खलु, सः भोक्तुं न प्रभवति, प्रवृत्तिपर्यन्ता रुचिः नागच्छति। किन्तु अन्ये तु इच्छा तु वर्तते रोगनिवृत्त्यर्थम्। अतः तत्र वैद्यस्य निकटे यदा गच्छति सः, वैद्यः किं ददाति, औषधं ददाति।
औषधं दत्वा यदि अन्नभक्षणे इच्छा अपेक्षते तर्हि औषधमेव स्वीकरोतु। अन्नभक्षणे इच्छा अपेक्षते इत्युक्तौ प्रवृत्तिपर्यन्ता रुचिः। यदा औषधं स्वीकरोति तदा वैषम्यम् अपगच्छति, तदा प्रवृत्ति इच्छा भवति तस्य, भोक्तुं शक्नोति। तदा अन्नं भुक्त्वा पुनः सः स्थूलः भवितुम् अर्हति, कृशत्वम् अपगच्छति। नाम यद्यपि पूर्वं उत्कटेच्छा वर्तते तथापि प्रवृत्तिपर्यन्ता रुचिः नास्ति। औषधस्वीकारानन्तरं प्रवृत्तिपर्यन्ता रुचिरागता। एवमेव प्रकृतेपि साधकस्य किमस्ति, ब्रह्मप्राप्तिः मुक्तिः, मुक्तिरेव परमपुरुषार्थः, ब्रह्मप्राप्तिरेव परमपुरुषार्थः। तादृश ब्रह्मप्राप्तिहेतुः विद्या। अतः मया विद्या साधनीया, विद्या मम अपेक्षते इति विद्यायाम् इच्छा वर्तते कस्यचित्, कथञ्चित् आगतं। किन्तु किं सञ्जातं, तादृश विद्येच्छा वर्तते चेदपि अयं श्रवणादिकं सम्यक् अनुष्ठातुं न प्रभवति। विद्या अपेक्षते चेत् नैरन्तर्येण श्रवणादिकं कर्तव्यं, किन्तु अतीव दुस्संस्कारवशात् सः तथा कर्तुं न प्रभवति। अतः तदर्थं किं करोति सः इत्युक्तौ प्रवृत्तिपर्यन्ता रुचिसिद्ध्यर्थं कर्मादिकम् आचरति। यदा कर्मादिकम् आचरति तदा विविदिषा उत्पद्यते। विविदिषा नाम श्रवणादिषु प्रवृत्तिपर्यन्ता रुचिः। तदा श्रवणादिषु प्रवृत्तिं सम्पाद्य श्रवणादिकं कृत्वा ब्रह्मज्ञानं प्राप्नोति इति क्रमः। एवञ्च द्विविधा इच्छा इति आदाय अत्र उपपादनं कर्तुं शक्यते। अयं विषयः अवगतः खलु? उदाहरणपूर्वकं एकवारं पठामि, श्रद्धया पश्यतु। अत्र इतोपि विशेषाः सन्ति। इति चेत् न अन्नद्वेषेण कार्श्यं प्राप्तस्य तत्परिहाराय अन्नविषय औन्मुख्यलक्षणायाम् इच्छायां सत्यामपि अन्नविषय औन्मुख्यलक्षणा इच्छा वर्तते तस्य। उत्कटे च औन्मुख्यलक्षण तन्मे भवतु इति इच्छा वर्तते तस्य अन्नविषये। सत्यामपि उत्कट जीर्णादिप्रयुक्त धातुवैषम्यात् धातुवैषम्यवशात् किं जातं, जीर्णादिकं न भवति तस्य। तत्र प्रवृत्तिपर्यन्ता रुचिः न जायते। तत्र नाम भोजने प्रवृत्तिपर्यन्ता रुचिः न जायते इति तद्रोचक औषधविधिवत्। तद्रोचक नाम प्रवृत्तिपर्यन्ता रुचिः यथा स्यात् तादृश औषधविधिः वत् इति दृष्टान्तः समाप्तः। इदानीं दार्ष्टान्तिकः। निरतिशय आनन्दरूपं ब्रह्म तत्प्राप्तौ विद्यासाधनम् इत्यस्मिन् अर्थे प्राचीन बहुजन्मानुष्ठित अनभिसन्धि फलक नित्य नैमित्तिक कर्मोपसञ्जात चित्तप्रसाद महिम्ना संपन्न विश्वासस्य पुरुषस्य ब्रह्मावाप्तौ विद्यायाञ्च तदौन्मुख्यलक्षणायाम् इच्छायां सत्यामपि। अयं क्रमः। तं पश्यतु समीचीनतया। प्राचीन बहुजन्मानुष्ठित नाम प्राचीनेषु बहुषु जन्मसु अनुष्ठितानि कर्माणि। कीदृशानि कर्माणि अनुष्ठितानि? अनभिसन्धिफलक नित्यनैमित्तिक कर्माणि। अनभिसन्धि इत्युक्तौ फलाभिसन्धिरहितं। इतोपि नित्यनैमित्तिक कर्म। नित्यं नैमित्तिकं च कर्म फलाभिसन्धिं विना आचरितवान् प्राचीन बहुजन्म प्रभृति अयम्। तद्वशात् तादृश कर्मोपसञ्जात, तादृश कर्मवशात् किं भवति? चित्तप्रसादः भवति, चित्तशुद्धिर्भवति। तादृश चित्तप्रसाद महिम्ना किं सञ्जातं? निर्तिशयानन्दरूपं ब्रह्म तत्प्राप्तौ विद्यासाधनम् इत्यस्मिन् अर्थे सम्पन्न विश्वासः अयं जातः पुरुषः। तस्मिन् अर्थे अस्य विश्वासः आगतः। एतस्मिन् अर्थे विश्वास आगमनार्थम् इदं सर्वं कृतवान्। बहुजन्म प्रभृति निष्कामकर्माचरणं कृतवान्। तेन च चित्तप्रसादः, चित्तशुद्धिर्जाता। चित्तशुद्धिवशाच्च निर्दिशयानन्दं ब्रह्म तत्प्राप्तो विद्यासाधनम् इत्यस्मिन् अर्थे तस्य विश्वासः आगतः। सम्यक्। तस्य एतादृशस्य पुरुषस्य ब्रह्मावाप्तौ विद्यायाञ्च तदौन्मुख्यलक्षणायाम् इच्छायां सत्यामपि
नाम ब्रह्मप्राप्तिर्भवतु, ब्रह्मप्राप्तिहेतुभूता विद्या अपि मे भवतु इति इच्छा वर्तते। औन्मुख्यलक्षणा इच्छा वर्तते। तथापि अनादिभवसञ्चित अनेकदुरितदोषेण आस्तिककामुकस्य हेयकर्मणि इव विषयभोगे प्रावण्यं सम्पादयेत प्रतिबन्धात् विद्यासाधने श्रवणादौ प्रवृत्तिपर्यन्ता रुचिः न जायते। भवतु तत्र एका कथा आसीत्। नाम कश्चन अतीव श्रद्धालुः, अतीव धर्माचरणं सम्यक् करोति। पूर्वं कश्चन ब्राह्मणोत्तमः कश्चन सर्व वेदाध्ययनं कृतवान्, शास्त्राध्ययनमपि कृतवान्, केवलम् अग्निहोत्रादिकर्म एव आचरति, किन्तु प्रातःकाले एव। प्रातःकाले सः कीदृशः भवति इत्युक्तौ स एव अपरः धर्ममूर्तिः श्रीरामः इव धर्माचरणं करोति, किन्तु रात्रौ तावत् मद्यपानादिकं मांसाहारादिकम् इत्यादिकं सर्वं करोति। इदानीम् अयम् आस्तिकः अयम् अतीव श्रद्धालुः, सर्वम् आचरति, किन्तु रात्रौ चेत् मद्यादिषु गच्छति। इदानीम् उपयोगः कः वर्तते तस्य? यत् प्रातःकाले यद्यत् सर्वं पुण्यार्जनं कृतं तत् सर्वम् अपगच्छति रात्रौ खलु। नाम कथा मात्रम् इदं भवतु। एतादृशस्य नाम कश्चन एवं भवेत् च भवतु। नाम एवं आस्तिककामुकः अयम्। आस्तिककामुकस्य हेयकर्मणि यथा प्रवृत्तिः तद्वत् अस्यापि निर्तिशयानन्दरूपं ब्रह्म तत्प्राप्तौ विद्यासाधनम् इत्यस्मिन् अर्थे विश्वासः आगतः। तथापि अनादिभवसञ्चित अनेकदुरितदोषेण, अनादिभवसञ्चित दुरितदोषवशेन किं भवति? प्रतिबन्धात् श्रवणादिषु प्रवृत्तिर्न भवति, ब्रह्मज्ञानसाधने प्रवृत्तिर्न भवति। भवति खलु। इदानीम् अस्माभिः चिन्तितं, नाम यदा एग्जाम्स् आगच्छति खलु, एग्जाम् इत्यस्य प्राक् अस्माकं किं भवति? भवतु अस्मिन् पर्याये किमपि न पठितं, अग्रिमे अग्रिम षाण्मासपरीक्षा अथवा अग्रिमवत्सरे एवं न कर्तव्यं, प्रथमदिनादारभ्य सम्यक् पठनीयम्, अन्तिमदिनेषु न स्थापनीयम् इति। ममापि पठनकाले तथैव आसीत्। भवतु नाम परीक्षावेलायाम् अस्माकं तथा आलोचना आगच्छति, अग्रिमे तथा कर्तव्यम् इति। किन्तु अग्रिमे किं भवति? अग्रिमेपि तथैव परीक्षा 10 दिनात् प्राक् यदा तदा एव परीक्षार्थं पठितुम् आरम्भं करोति। एवं नाम इच्छा वर्तते चेदपि प्रवृत्तिपर्यन्ता रुचिः यथा लोके न दृश्यते, तद्वत् अस्यापि ब्रह्मज्ञाने इच्छा वर्तते, तथापि प्रवृत्तिपर्यन्ता रुचिः न जायते, विविदिषा नास्ति। तादृशप्रवृत्तिपर्यन्तरुचिसिद्ध्यर्थम् अनादिभवसञ्चितदुरितदोष अपगमेन प्रतिबन्धापगमेन प्रवृत्तिपर्यन्तरुचिसिद्ध्यर्थं कर्मानुष्ठानम् अपेक्षते इति प्रकृते सिद्धान्तः। आचार्य, वदतु। यदि कश्चन बहुषु जन्मसु फलाभिसन्धिरहिततया अनुसन्धितया कर्माणि कृतवान् तर्हि तस्य तु चित्तशुद्धिः जाता। चित्तशुद्धौ सत्यां तस्य पुनः किमर्थं? सम्यक्, समीचीनः प्रश्नः। नाम कर्मभिः तस्य दुरितदोषाः अपगताश्चेत् बन्धकमेव नास्ति, कथम् अस्य प्रवृत्तिपर्यन्ता रुचिः न भवति इति। तत्र एवं चिन्तनीयम्, अस्माकं कर्माणि इदानीं दृश्यमानानि न सन्ति खलु, अतीन्द्रियाणि कर्माणि। अतः फलं दृष्ट्वा अनुमानं कर्तव्यम्। अस्य कथं वर्तते स्थितिः इत्युक्तौ, मोक्षे इच्छा वर्तते, ब्रह्मज्ञानं कथञ्चित् सम्पादनीयम् इति इच्छा वर्तते, तथापि श्रवणादिकं सम्यक् कर्तुं न प्रभवति, विषयभोगलालसः वर्तते इति विरुद्ध धर्मद्वयं दृष्ट्वा एवं चिन्तनीयं, तस्य प्राचीनबहुजन्मानुष्ठितकर्मवशात् विश्वासप्रतिबन्धककर्मनिवृत्तिमात्रं जातं। नाम निर्तिशयानन्दं ब्रह्म तत्प्राप्तिः ब्रह्मज्ञानम् इति विषये विश्वासप्रतिबन्धकानि यानि दोषाणि, ये दोषाः, तेषां दोषाणामेव अपनयः जातः पूर्वकर्मभिः।
अतिरिक्तदोषाः इतोपि सन्ति ते निवर्तनीयाः तदर्थम् इदानीम् अस्मिन्नपि जन्मनि कर्माणि कर्तव्यानि नो चेत् सः उत्पन्नः एव विरागी उत्पद्यते साक्षात् अत्रैव गच्छति सन्यासाश्रमे गच्छति बहवः तथैव भवन्ति खलु उत्पन्नमात्रेण विरागिणः उत्पन्नाः भवन्ति वैराग्येण उत्पन्नाः भवन्ति सन्यासाश्रमेषु गच्छन्ति बहवः तथा दृश्यन्ते किन्तु अस्य अस्य तेषां तथा स्थितिर्भवतु तेषां पूर्वजन्मसु सर्वेषां दुरितकर्मणां निवृत्तिर्जाता अस्य तु केवलं तस्मिन् अर्थे नाम विश्वासप्रतिबन्धक कर्मनिवृत्ति मात्रं जातं प्रवृत्तिप्रतिबन्धक कर्मनिवृत्तिः न जाता तादृशपुरुषविषये इयं चिन्ता अवगतं वा अयं विषयः आमाचार्य तर्हि तत्र एवं वक्तुं शक्नोमि तस्य केवलं विश्वास माने ब्रह्मज्ञानप्राप्तो ये या विश्वासः अपेक्षते तस्य प्रतिबन्धस्य निवारणं जातं न तु चित्तशुद्धि जाता इति यदि चित्तशुद्धि जायते चेत् सम्पूर्णचित्तशुद्धिर्नास्ति किन्तु चित्तशुद्धिस्तु जाता यदि चित्तशुद्धिः ईषदपि नास्ति तर्हि विश्वासोऽपि न स्यात् चित्तशुद्धिरस्ति किन्तु सम्पूर्णा चित्तशुद्धिर्नास्ति इतोपि चित्तं शोधनीयमस्ति तस्य अर्धं शुद्धमस्ति तस्य चित्तं तथा इतोपि अग्रे आगच्छति नाम सन्यासविषये अपि किञ्चित् कर्मनिवर्त्याः दोषाः केचन सन्ति सन्यासनिवर्त्याः दोषाः अन्ये सन्ति इति तत्र कर्मबाहुल्यम् इतोपि अग्रे वक्ष्यति आचार्यः अतः तद्रूपेण अत्रापि एवं स्थापनीयं विश्वासप्रतिबन्धक दोषनिवृत्तिः जाता प्रवृत्तिप्रतिबन्धक दोषनिवृत्तिः अपेक्षिता तदर्थं कर्माचरणम् अस्मिन्नपि जन्मनि अपेक्षते साधारण्येन ये इदानीं वेदान्तशास्त्रे प्रविष्टाः तेषां सर्वेषां स्थितिः एवमेव भवति मामपि संयुज्य इति मन्ये नाम कथञ्चित् भवति मोक्षे इच्छा सर्वेषां भवति किन्तु प्रवृत्तिपर्यन्ता रुचिर्न भवति तत् साधनीयम् अस्मादृशानां विषये इति मन्ये आचार्य काचित् शङ्का वर्तते पृच्छतु तत्र विविधा इच्छा इति उक्तम् उत्कटेच्छा इत्येका प्रवृत्तिपर्यन्ता रुचिः इत्येका तत्र विविदिशापदेन प्रवृत्तिपर्यन्ता रुचिः ग्राह्या इति उक्तम् अत्र तु उत्कटेच्छा सिद्धौ अपि कर्माणि अपेक्षितानि इति दृष्टं पुनः प्रवृत्तिपर्यन्तरुचिसिद्ध्यर्थमपि कर्माणि अपेक्षितानि इति दृष्टम् तथा नास्ति अत्र किमस्ति सत्यं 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 नाम किमस्ति भवतु सम्यक् पृष्टं समीचीनः प्रश्नः इदानीं उभयत्रापि कर्मापेक्षा वर्तते किन्तु नाम इदानीं तादृश इच्छायां का गतिः इति प्रश्नो वा नाम इदानीं औत्कट्य विषयोन्मुख्यलक्षण इच्छा सिद्ध्यर्थं कर्मापेक्षा इत्युक्तं खलु तत्र कर्मसु कथं प्रवृत्तिः इति सन्देहो वा आम् तत्र तु तर्हि कर्मणां कानि कर्माणि तत्र उपयुज्यन्ते कानि कर्माणि अत्र उपयुज्यन्ते इति नाम एवं विभागः कर्तव्यः इदानीं भगवद्गीतायाम् अर्जुनं प्रति श्रीकृष्णः उपदिशति किमिति कुरु कर्मैव तस्मात् त्वम् इति तत्र अन्या आलोचना मास्तु कर्म करोतु इत्येव इदानीं तद्वत् कस्यचित् एवं जातं मोक्षे इच्छा इत्यादिकं किमपि नासीत् पूर्वं कदाचित् जन्मनि किं सञ्जातं गुरुः उक्तवान् निरभिसन्धि कर्म करोतु नित्यनैमित्तिकानुष्ठानं निरभिसन्धि करोतु इत्युक्तवान् अथवा अयमेव नित्यविधिर्वर्तते खलु इदानीं सन्ध्यावन्दनादीनां नित्यविधिः वर्तते यावज्जीवं सन्ध्यावन्दनादिकं कर्तव्यमिति अग्निहोत्रादिकं तत् यथावत् कृतवान् तत्र किमपि फलं बुद्धौ न स्थापितवान् किन्तु कर्माचरणं कृतवान् गुरूपदेशाद्वा नित्यविधिवशाद्वा यः सम्यक् कर्माचरणं कृतवान् तस्य स्वतः एव प्रतिबन्धकानि कानिचन अपगतानि प्रतिबन्धकापगमे सति अस्य विश्वासः आगतः तदनन्तरं नाम विश्वासः आगतः इत्युक्तौ इदानीं विषये औन्मुख्यलक्षणा इच्छा आगता तदनन्तरं विचारः इदानीं क्रियते
अवगतं नाम प्रथमतः विषयोन्मुख्यलक्षण इच्छा सिद्ध्यर्थं तु ज्ञानं बुद्धौ स्थापयित्वा अयं कर्म न कृतवान्, केवलं विधिवशात् कर्म कृतवान्। तादृश विधिवशात् कर्मकरणमात्रेण अस्य विषये उत्कटेच्छा सञ्जाता। अवगतम् अयं विषयः अवगतः, सन्देहः अपगतः? आम् तर्हि विविदिषा सिद्ध्यर्थमपि हम्म। तानि नित्यादीनि एव कर्माणि पुनः सज्ञानं कर्तव्यानि। किन्तु ज्ञानं मनसि निधाय कर्तव्यं, नाम ज्ञानार्थत्वेन कर्तव्यं। ब्रह्मसूत्रेष्वपि अयं विषयः आगतः। तदा पूर्वं तु सः कथं कृतवान्, इदं नित्यं कर्म मया कर्तव्यम्, इदानीं मम एतादृशं जन्म लब्धम्, एतादृशजन्मवशात् नित्यकर्म मया कर्तव्यम् इति केवलं कर्तव्यबुद्ध्या कृतवान्। इदानीं तु ब्रह्मज्ञानार्थं करोमि, नाम ब्रह्मज्ञानसाधनेषु श्रवणादिषु मे प्रवृत्तिर्भवतु इति इच्छया करोति। अवगतम्? आम् आम् आचार्य, आम् अभवत्। तादृश नाम अत्र इदं फलभेदः दृश्यते। तत्र केवलं कर्तव्यत्वेन करोति, इदानीं प्रवृत्तिर्मे भवतु नाम विघ्ननिवृत्तिः, प्रवृत्तिर्मे भवतु इत्यपि नास्ति। प्रवृत्तिप्रतिबन्धकानि यानि कर्माणि सन्ति तेषां निवृत्तिर्भवतु इति इच्छया करोति, प्रायश्चित्तवत् करोति। इदानीं अस्तु पूर्वं केवलं नित्यनैमित्तिक नाम विधिवत् कृतवान्, इदानीं प्रायश्चित्तवत् दुरितनिबर्हणार्थत्वेन कृतवान् इत्येव व्यत्यासः। अन्यः संशयः कोऽपि? भवतु, अग्रे गच्छामः। अयं विषयः अवगतः खलु, सम्पूर्णः विषयः? नाम एतादृश औन्मुख्यलक्षण इच्छायां सत्यामपि विविदिषा सिद्ध्यर्थं नाम प्रवृत्तिपर्यन्तरुचिसिद्ध्यर्थं कर्मादिकं कर्तव्यम् इति। भवतु, अग्रे गच्छामः। विवरणानुसारिणस्तु आहुः प्रकृतिप्रत्ययार्थयोः प्रत्ययार्थस्य प्राधान्यम् इति सामान्यन्यायात् इच्छाविषयतया शब्दबोध्ये शाब्दसाधनतान्वयः इति स्वर्गकामादिवाक्ये क्लुप्तविशेषन्यायस्य बलवत्वात् अश्वेन जिगमिषति असिना जिघांसति इत्यादि लौकिकप्रयोगे अश्वादिरूपसाधनस्य तदन्वेष्टव्यं तद्वा विजिज्ञासितव्यं मन्तव्यो निदिध्यासितव्यः इत्यादि प्रयोगे प्रत्ययार्थविधेश्च संप्रत्ययाभीते इच्छाविषये एव गमनादौ अन्वयस्य व्युत्पन्नत्वाच्च प्रकृत्यभीतायां विद्यायां यज्ञादीनां विनियोगः। भवतु, इदानीं भामतीकाराणां पक्षः समाप्तः। इदानीं विवरणानुसारिणां पक्षः उच्यते। इतः पूर्वम् अस्माभिः किं चिन्तितम्? विविदिषार्थत्वेन कर्मणाम् उपयोगः, नाम कर्मभिः विविदिषा जायते, प्रवृत्तिपर्यन्ता रुचिर्जायते इति। तत्र श्रुतिवाक्येपि यज्ञेन विविदिषन्ति इत्यत्र तृतीयार्थसाधनत्वस्य प्रत्ययार्थे इच्छायाम् अन्वयः इति उक्तम्, अस्माभिः अन्वयः कृतः। किन्तु प्रकृतिप्रत्ययार्थयोर्मध्ये प्रत्ययार्थस्य प्राधान्यमिति सामान्यनियमः। विशेषनियमः कश्चन वर्तते। इच्छेष्यमाणयोर्मध्ये इष्यमाणस्य प्राधान्यम् इति अत्र वर्तते। इच्छा विषयतया शब्दबोध्ये एव शाब्दसाधनतान्वयः। इच्छा विषयत्वेन शब्दे यः अर्थः बोध्यते तस्मिन्नेव साधनत्वस्य अन्वयः, शाब्दसाधनत्वस्य अन्वयः। तत्र ज्योतिष्टोमयागवाक्यम् उदाहरणं, तत्र ज्योतिष्टोमेन स्वर्गकामो यजेत इति वर्तते। ज्योतिष्टोमेन इति तृतीया साधनत्वम् अवगम्यते खलु। तत् साधनत्वं नाम ज्योतिष्टोमयागस्य किं प्रति साधनत्वं वर्तते इत्युक्तौ स्वर्गेच्छां प्रति साधनत्वम् इति उच्यते वा अस्माभिः? स्वर्गकामः इति वर्तते, कामः इत्यत्र प्रत्ययार्थः इच्छा वर्तते। एवञ्च स्वर्गेच्छा साधनत्वं ज्योतिष्टोमयागस्य इति वदन्ति वा? नैव खलु। इष्यमाणः यः स्वर्गः तत् साधनत्वमेव ज्योतिष्टोमयागस्य इति।
एवञ्च इच्छाविषयतया शब्दबोध्यं यद्वर्तते तत्रैव शाब्दसाधनतान्वयः इति ज्योतिष्टोमवाक्ये दृष्टम्। तद्वदेव यज्ञेन विविदिशन्ति इत्यत्रापि यज्ञादीनां विविदिषा साधनत्वं न वक्तव्यं। विविदिषा विषयभूता या विद्या तत्साधनत्वमेव वक्तव्यम् इति विवरणाचार्याणां पक्षः। लोकेऽपि इदं दृश्यते। अयमर्थः अवगतः खलु? न्यायः, नूतनः न्यायः, विशेषन्यायः, इच्छाविषयतया शब्दबोध्ये शाब्दसाधनतान्वयः इति। इयं पङ्क्तिः एकवारं तस्य पङ्क्तेः समन्वयः क्रियते चेत्। इच्छाविषयतया इति वा? हा हा। इच्छाविषयतया शब्दबोध्ये एव शाब्दसाधनतान्वयः इति। नाम अत्र ज्योतिष्टोमया वाक्यं पश्यतु। ज्योतिष्टोमेन स्वर्गकामो यजेत इति वर्तते। स्वर्गकामः इत्यत्र कामः इति प्रत्ययार्थः कः भवति? कामना, इच्छा भवति। प्रकृत्यर्थः स्वर्गः भवति। इदानीं ज्योतिष्टोमेन इति साधनत्वं प्रत्ययार्थे इच्छायाम् अन्वेति वा अथवा स्वर्गे अन्वेति वा इत्युक्तौ वस्तुतः किं स्यात्? प्रत्ययार्थस्य प्रधानत्वात् इच्छायाम् अन्वयः इति स्यात्। किन्तु तथा नास्ति। स्वर्गेच्छा साधनत्वं ज्योतिष्टोमस्य नास्ति। इच्छा विषयतया शब्दबोध्यः यः स्वर्गः इच्छा विषयतया शब्देन बोध्यते। तत्र इच्छा विषये स्वर्गे एव शाब्दसाधनत्वं, शब्दोक्तं साधनत्वम् अन्वेति। एवञ्च स्वर्गसाधनत्वं ज्योतिष्टोमयागस्य इति तत्र न्यायः। अवगतो वा? आम्, अवगतम्। एवमेव विद्यावाक्येऽपि वक्तव्यं। यज्ञेन विविदिशन्ति इत्युक्तौ यज्ञसाधनत्वं कुत्र अन्वेति इति वक्तव्यं। तत्र इच्छा विषयभूतायां विद्यायां, न तु विद्येच्छायां, विविदिषायां न तस्य अन्वयः। तत्र लौकिकमपि वाक्यं वर्तते। अश्वेन जिगमिषति। जिगमिषति इत्युक्तौ गन्तुमिच्छति। अश्वेन गन्तुमिच्छति इत्युक्तौ गतिसाधनत्वम् अश्वस्य वर्तते वा, गमनेच्छा साधनत्वं वर्तते वा? इच्छासाधनत्वम् अश्वस्य नास्ति, गमनसाधनत्वमेव वर्तते। इच्छा विषय गमनसाधनत्वमेव अश्वस्य। एवम् असिना जिघांसति। जिघांसति नाम हन्तुमिच्छति। असेः इच्छासाधनत्वं वर्तते वा? न, हननसाधनत्वं वर्तते। इच्छा वर्तते चेत् सः कथञ्चित् असिमानीय हन्ति खलु। एवञ्च असिना जिघांसति इत्यत्रापि लौकिकप्रयोगे सर्वत्रापि इदानीं तदन्वेष्टव्यं तद्वा विजिज्ञासितव्यम् इति सर्वत्रापि विधिः सर्वमपि प्रकृत्यर्थे एव गच्छति। एवञ्च अत्र इदमेव स्थापनीयम्। इच्छा विषयत्वेन यदवगम्यते तस्यैव प्राधान्यम्, इच्छायाः प्राधान्यं न भवति। एवञ्च प्रकृतेऽपि विद्यासाधनत्वमेव कर्मणां, विविदिषासाधनत्वं नास्ति इति अत्र प्रत्याभिहितां विद्यायां यज्ञादीनां विनियोगः इति विवरणपक्षः भवति। ननु तथा सति यावद्विद्योदयं कर्मानुष्ठानापत्या त्यजतैव हि तज्ञेयं त्यक्तुः प्रत्यक् परं पदम् इत्यादि श्रुतिसिद्धा कर्मत्यागरूपस्य सन्न्यासस्य विद्यार्थता पीड्येत। भवतु। इदानीं किमस्ति? कर्मणां विद्यासाधनत्वं खलु। विद्यासाधनत्वं नाम विद्योत्पत्तिपर्यन्तं कर्माणि कर्तव्यानि इत्येव उक्तं भवति खलु। इदानीं तुषविमोकः यावत्पर्यन्तं भवति तावत्पर्यन्तम् अवहननं क्रियते। एवञ्च दृष्टफलोद्देशेन कर्म विहितं चेत् फलोदयपर्यन्तं कर्म कर्तव्यम्। एवञ्च विद्योत्पत्तिपर्यन्तं कर्म कर्तव्यमेव भवति। एवञ्च त्यजतैव हि तज्ञेयं, नाम तद्ब्रह्म त्यजतैव ज्ञेयं, कर्म त्यक्त्वैव ज्ञेयं, कर्मसन्न्यासं स्वीकृत्यैव ब्रह्म ज्ञातव्यं भवति इति या परिपाटिः वर्तते। नाम ज्ञानस्य त्यागहेतुत्वं, कर्मसन्न्यासहेतुत्वं यद्वर्तते, नाम कर्मसन्न्यासस्य ज्ञानहेतुत्वं यद्वर्तते तत् पीड्येत, तस्य हानिः स्यात्। यतः विद्योत्पत्तिपर्यन्तं कर्मैव कर्तव्यं, तत्र कर्मसन्न्यासः मध्ये वक्तुं न शक्यते इति चेत् न।
प्राग्बीजावापात् कर्षणं तदनन्तरम् अकर्षणम् इति कर्षणाकर्षणाभ्यां व्रीह्यादि निष्पत्तिवत् आरुरुक्षोर्मुनेर्योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते इत्यादि वचनानुसारेण चे चेतस चित्तशुद्धि विविदिषादिरूप प्रत्यक् प्रावण्योदय पर्यन्तं कर्मानुष्ठानं ततः सन्न्यासः इति कर्म तत्सन्न्यासाभ्यां विद्यानिष्पत्त्यभ्युपगमात् किमस्ति आरुरुक्षोर्मुनेर्योगं प्रथमतः इदं गृह्णातु यद्यपि कर्मणां विद्यासाधनत्वं वर्तते तथापि विद्योत्पत्तिपर्यन्तं कर्मैव कर्तव्यमिति नास्ति इदानीं सस्योत्पत्तिः भवति खलु क्षेत्रे सस्योत्पत्तिपर्यन्तं कर्षणं साधनं भवति वा न वा कर्षणं साधनं भवति तथापि सस्योत्पत्तिपर्यन्तं कर्षणमेव कर्तव्यमिति नास्ति कर्षणं कियत्पर्यन्तं क्रियते तत्र क्षेत्रशुद्धिपर्यन्तं कर्षणं क्रियते क्षेत्रशुद्ध्यनन्तरं बीजावापं कृत्वा कर्षणं त्यज्यते बीजावापानन्तरं पुनः कर्षणं न कर्तव्यम् एवञ्च प्राग्बीजावापात् कर्षणं तदनन्तरम् अकर्षणम् इति कर्षणाकर्षणाभ्याम् उभाभ्यां यथा सस्योत्पत्तिः व्रीह्यादीनाम् उत्पत्तिः तद्वत् प्रकृतेपि चेतसशुद्धिपर्यन्तं चित्तशुद्धिपर्यन्तं कर्म कर्तव्यं तदनन्तरं कर्मत्यागपूर्वकं ज्ञानसाधनं कर्तव्यं ज्ञानोत्पत्तिः तदा भवति अवगतम् एवञ्च तत्र गीतायां वर्तते आरुरुक्षोर्मुनेर्योगं कर्मकारणम् उच्यते आरुरुक्षुः इत्युक्तौ अधिरोहणं कर्तुम् इच्छा यस्य वर्तते सः आरुरुक्षुः किम् अधिरुह्यते तेन इत्युक्तौ योगम् आरुरुक्षुः यः योगरूपं स्थानं अधिरोहितुम् इच्छति तस्य कर्मकारणम् आरुरुक्षोः योगम् आरुरुक्षोः मुनेः कर्मकारणम् उच्यते योगारूढस्य यः आरूढः कर्मबलात् कर्मबलवशात् कर्म कृत्वा कृत्वा योगस्थितिं यः प्राप्तवान् सः आरूढस्य तस्यैव शमः उपशमः नाम कर्मत्यागः कारणम् इत्युच्यते नाम योगप्राप्तिपर्यन्तं योगः नाम अत्र चित्तशुद्धिपर्यन्तं कर्मकरणं तदनन्तरं कर्मत्यागः तस्यैव कर्मत्यागः कारणं भवति इति उक्तं भवति इत्यादि वचनानुसारेण चित्तशुद्धि विविदिषारूप प्रत्यक् प्रावण्योदय पर्यन्तं कर्मानुष्ठानं ततः सन्न्यासः इति कर्म तत्सन्न्यासाभ्यां विद्यानिष्पत्त्यभ्युपगमात् कर्म तत्सन्न्यासाभ्यां विद्यानिष्पत्तिः उक्तं च नैष्कर्म्यसिद्धौ प्रत्यक् प्रवणतां बुद्धेः कर्माण्युत्पाद्य शुद्धितः कृतार्थान् न्यस्तमायान्ति प्रावृडन्ते घना इव किमस्ति बुद्धेः प्रत्यक् प्रवणतां नाम प्रवणता नाम डौन् बहिः प्रवणता वर्तते प्रत्यक् प्रावण्यम् अपेक्षते बुद्धेः प्रत्यक् प्रावण्यं यावत् यथा भवति तथा शुद्धितः शुद्धिवशात् कर्माण्युत्पाद्य नाम चित्तस्य शुद्धिं सम्पाद्य प्रत्यक् प्रवणतां सम्पाद्य कृतार्थानि सन्ति कर्माणि अस्तमायान्ति कर्मणाम् अस्तता भवति नाम कर्मसन्न्यासः यथा प्रावृडन्ते घनाः वर्षाकालस्य अन्ते घनानां मेघानां नाशः विलयः तद्वत् कर्मणामपि चित्तशुद्ध्यनन्तरं विलय एव इति नैष्कर्म्यसिद्धौ वचनं भवतु अन्ततो गत्वा किं सञ्जातं कर्मणां ज्ञानार्थत्वपक्षेपि चित्तशुद्धिपर्यन्तमेव कर्मणाम् अनुष्ठानं चित्तशुद्ध्यनन्तरं कर्मानुष्ठानं नास्ति कर्मसन्न्यास एव इति भवतु इदानीं तत्र एवं पुनः सन्देहः आगच्छति कर्मणां विद्यार्थत्वपक्षेपि विविदिषापर्यन्तमेव कर्मानुष्ठाने विविदिषार्थत्वपक्षात् कः भेदः इति चेत् अस्माभिः चिन्तितं खलु पूर्वं विविदिषार्थत्वपक्षः कर्माणि विविदिषार्थानि इति पक्षे विविदिषोत्पत्तिपर्यन्तं कर्मापेक्षा विविदिषा नाम
प्रवृत्तिपर्यन्ता रुच्यर्थं या चित्तशुद्धिः अपेक्षते तादृश चित्तशुद्धिपर्यन्तं चित्तशुद्धिरेव प्रवृत्तिपर्यन्त रुच्युत्पादकं वर्तते नाम सम्पूर्णा चित्तशुद्धिरपेक्षते भवतु एवञ्च कर्मणां विविधिषार्थत्वपक्षे कियत्पर्यन्तं कर्माणि कर्तव्यानि विविधिषोत्पत्तिपर्यन्तं नाम सम्पूर्णचित्तशुद्धिपर्यन्तम् इदानीं कर्माणि विद्यार्थानि इति पक्षे कियत्पर्यन्तं कर्मानुष्ठानमस्ति विविधिषोत्पत्तिपर्यन्तं नाम सम्पूर्ण चित्तशुद्धिप्राप्तिपर्यन्तमेव कर्मानुष्ठानम् हौदु उभयमपि विद्यार्थत्वपक्षे विविधिषार्थत्वपक्षे पक्षद्वयेपि चित्तशुद्धिपर्यन्तमेव कर्मानुष्ठानं ततः कर्मसन्न्यासः इति वर्तते इदानीं पूर्वपक्षापेक्षया नाम विविधिषापक्षापेक्षया विद्यार्थत्वपक्षे कः भेदः आगतः इति भवति संशयः अवगतं वा अयं संशयः अवगतो वा आम् आचार्य अवगतं खलु भवतु कः भेदः अनयोः इति चेत् तत्र उच्यते कर्मणां विद्यार्थत्वपक्षे द्वारभूतविविधिषा सिद्ध्यनन्तरम् उपरतावपि फलपर्यन्तानि विशिष्टगुरुलाभनिर्विघ्नश्रवणमननादि साधनानि निवृत्तिप्रमुखानि सम्पाद्य विद्योत्पादकत्वनियमोऽस्ति विविधिषार्थत्वपक्षे तु श्रवणादिप्रवृत्तिजनन समर्थोत्कटेच्छा सम्पादनमात्रेण कृतार्थतेति न अवश्यं विद्योत्पादकत्वनियमः एते वदन्ति तत्र महद्वैलक्षण्यं वर्तते किञ्चित् किमिति इत्युक्तौ इदानीं कर्मभिः किं जायते अपूर्वं जायते खलु कर्मणाम् अपूर्वजनकत्वं वर्तते इदानीं कर्माणि विविधिषार्थानि इत्युक्तौ कर्मभिः अपूर्वं जायते अपूर्वेण च विविधिषा उत्पद्यते नाम प्रवृत्तिपर्यन्ता रुचिः आगच्छति यदा फलमुत्पन्नं प्रवृत्तिपर्यन्ता रुचिः यदा जाता तदा अपूर्वमिदं नष्टं पुनः कर्मणाम् अनन्तरं किमपि कर्तव्यं किमपि न भवति अपूर्वं नष्टं सर्वमपि नष्टं किन्तु कर्माणि विद्यार्थानि इति पक्षे किमस्ति विविधिषोत्पत्त्यनन्तरमपि नाम प्रवृत्तिपर्यन्ता रुचिः उत्पद्यते सः प्रवर्तते श्रवणादिषु तथापि अपूर्वस्य नाशो न भवति यतः अपूर्वस्य फलं किमस्ति विद्योत्पत्तिः नाम विद्योत्पत्त्यर्थं यद्यदपेक्षते तत्सर्वं सम्पादयति कर्मजन्यम् अपूर्वं नाम विशिष्टः गुरुः अपेक्षते विद्या अपेक्षते चेत् किं स्यात् विशिष्टगुरुलाभः अपेक्षते समीचीनः गुरुः केवलं प्रवृत्तिपर्यन्ता रुचिः वर्तते चेत् अलं न भवति खलु इदानीं मम कथञ्चित् कर्तव्यं तत् विद्यासम्पादनीया इति वर्तते प्रवृत्तिपर्यन्ता रुचिरपि वर्तते किन्तु उपदेष्टुं गुरुः नास्ति कः लाभः अतः इदं नित्यनैमित्तिकं कर्म यदस्माभिः कृतं विद्यार्थत्वेन तत् किं करोति विशिष्टगुरुलाभार्थम् उपयुज्यते एवञ्च निर्विघ्न श्रवणमननादि साधनं यथा स्यात् तथा करोति तथा सम्पादयिष्यति एवञ्च विद्योत्पत्तिपर्यन्तं यद्यदपेक्षते तत्सर्वमपि सिद्धं करोति कर्मजन्यम् अपूर्वं विद्यार्थत्वपक्षे विविधिषार्थत्वपक्षे तन्नास्ति विविधिषा यदा उत्पद्यते तदा कर्माणि कृतार्थानि नष्टानि भवन्ति विद्यार्थत्वपक्षे तु विद्योत्पत्तिपर्यन्तं तेषां कृतकृत्यता नास्ति अतः सर्वं सम्पादयिष्यति इति पक्षद्वये महान् भेदः वर्तते इति अत्र सिद्धान्तिनः वदन्ति नाम एते विवरणानुसारिणः अवगतं खलु अग्रे गच्छामि वा आचार्य विविधिषार्थत्वपक्षे तर्हि गुरुलाभः कथं स्यात् नाम तेषां तत्सर्वं स्वयमेव आगच्छति इति वदन्ति नाम तथा विचारः न कृतः तस्मिन् पक्षे नाम अत्र एवं भाति कदाचित् अपयदीक्षितेन्द्रैः एवं क्रियते प्रथमं यः पक्षः उच्यते तदनन्तरं द्वितीयः पक्षः एव श्रेयान् इति दृष्ट्या वदन्ति नाम कर्मणां विविधिषार्थत्वं मास्तु विद्यार्थत्वमेव उचितम् इति बुद्धौ संस्थाप्य एतैः एवं रचितम् अपयदीक्षितेन्द्रैः एवमेव
नाम अयमेव मुख्यः पक्षः, विविदिषार्थत्वं मास्तु विद्यार्थत्वमेव भवतु इति अभिप्रायः। अस्तु भवतु। अस्तु इतोपि वर्तते नाम तत्र सन्न्यासेनापि अपूर्वं जायते इति। इदानीं विविदिषार्थत्वपक्षेपि किं क्रियते, सन्न्यासेन किञ्चित् अपूर्वं भवति, तादृश अपूर्वं गुरुलाभादिकं सम्पादयिष्यति, विशिष्टगुरुलाभादिकं सम्पादयिष्यति इति कथञ्चित् तत्र उपपादनं तु कर्तुं शक्यते, किन्तु अयं पक्षः श्रेयान् इति भाति, तावदेव। तत्र उपपादनं सम्भवति कथञ्चित्। अवगतम्। इति अयं भेदः। गौतमधर्मसूत्रेष्वपि यस्यैते 40 संस्काराः इति स्मृतिमूले कर्मणाम् आत्मज्ञानयोग्यतापादक मलापकर्षण गुणाधानलक्षण संस्कारार्थत्वपक्षे इव इति। नाम गौतमधर्मसूत्रे किमागतं, यस्यैते 48 संस्काराः, नाम सर्वेपि संस्काराः मिलित्वा 48 संस्काराः भवन्ति इति ते उक्तवन्तः। कथञ्चित् नाम सर्वेषां संग्रहं कृत्वा ते संस्काराः किं कुर्वन्ति इत्युक्तौ आत्मज्ञानार्थं मलापकर्षणम् अपेक्षितं, मलापकर्षणं गुणाधानञ्च, एवञ्च मलापकर्षणपूर्वक गुणाधानरूप संस्काराः सर्वे, नाम लौकिकसंस्काराः ये सन्ति ते सर्वेपि संस्काराः आत्मज्ञानयोग्यतामपि सम्पादयिष्यन्ति यदि तद्दृष्ट्या क्रियते। अवगतं? यदि तद्दृष्ट्या क्रियते तर्हि सर्वेपि संस्काराः तथा गुणाधानद्वारा, इदानीम् अत्र भवतु तैः संस्कारैः गुणाधानं क्रियते, गुणाधानेन किं भवति, मलापकर्षणद्वारा ज्ञानलाभः यथा स्यात् तथा अयं संस्कारः गुणाधानं करोति इति तत्र तेषां पक्षः गौतमधर्मसूत्रकाराणां। तस्मिन् पक्षे इव प्रकृतेऽपि पक्षे विद्यासाधनानि कर्माणि सर्वं सम्पाद्य ज्ञानं दास्यन्ति इत्येव अभिप्रायः। तत्र महान् कोलाहलः किमपि नास्ति, विद्योत्पादकत्वनियमः कर्मणां वर्तते अस्मिन् पक्षे इत्येव बुद्धौ स्थापनीयम्। भवतु, अग्रे गच्छामि। ननु केषां कर्मणाम् उदाहृतश्रुत्या विनियोगः बोध्यते इति किञ्चित् आरम्भं कुर्मः। इतोपि 10 निमेषाः सन्ति खलु, 10 निमेषाः न 15 निमेषाः सन्ति, इदमपि सम्पन्नं भवति। भवतु, एतावता कर्मणां कुत्र विनियोगः इति उक्तं, केषां कर्मणां विनियोगः इति प्रकृते विचारः। बहुविधानि कर्माणि सन्ति, काम्यकर्माणि, निमित्तकर्माणि, नित्यकर्माणि इति बहूनि। तेषु कीदृशं कर्म अपेक्षते विद्यासाधनार्थम् इति तत्। ननु केषां कर्मणाम् उदाहृतश्रुत्या विनियोगः बोध्यते, अत्र कैश्चित् उक्तम्। अत्रापि बहवः पक्षाः आगच्छन्ति। वेदानुवचनेन इति ब्रह्मचारिधर्माणां, यज्ञेन दानेन इति गृहस्थधर्माणां च, तपसा अनाशकेन इति वानप्रस्थधर्माणां च उपलक्षणम् इत्याश्रमधर्माणामेव विद्योपयोगः। अतएव विहितत्वाच्च आश्रमकर्मापि इति शारीरकसूत्रे विद्यार्थकर्मसु आश्रमकर्मपदप्रयोगः। भवतु, आश्रमकर्मणां विद्यासाधनत्वम् इति। आश्रमकर्मणामेव इति कथं ज्ञायते इत्युक्तौ तत्र वेदानुवचनेन इति वर्तते। वेदानुवचनं नाम वेदपठनं। वेदपठनं केषां धर्मः, ब्रह्मचारिणां धर्मः। तमेतं वेदानुवचनेन ब्राह्मणा विविदिशन्ति यज्ञेन दानेन इति। यज्ञं दानम् इति गृहस्थधर्मः, किञ्च गृहस्थाश्रमः तेन उपलक्षितः। अनन्तरं तपसा अनाशकेन, अनाशकं तपः। तपः नाम कायक्लेशादिलक्षणं तपो नास्ति, अनाशकं तपः। हितमितमेध्याशनं हि तपः इति तत्र भामत्यां प्रतिपादितं। हितम् आहारं,
मितं यावदपेक्षते तावत् मितं शुचि मेध्यं येन केनापि पाकः कृतः चेत् तथा न स्वीकार्यं हितं स्वीकार्यं तदपि मेध्यं भवेत् तदपि मितम् अधिकं न स्वीकर्तव्यम् अल्पमपि न स्वीकर्तव्यं मितं यावदपेक्षते तावत् स्वीकर्तव्यं तावदेव एतादृशं तपः नाम उपवासादिनियमः यः वर्तते वानप्रस्थानां तादृश तपः अनाशकं तपः अत्र अभिप्रेतः भवतु एवञ्च अत्र आश्रमिणां ब्रह्मचारी गृहस्थ वानप्रस्थ आश्रमिणां ग्रहणात् आश्रमधर्माणामेव विद्योपयोगः इति अत्र ज्ञायते अस्य उपोद्बलकं वर्तते शारीरिकसूत्रेषु ब्रह्मसूत्रेषु विहितत्वाच्च आश्रमकर्मापि इति अत्र आश्रमकर्मापि विद्यार्थत्वेन विहितम् इति तत्र सूत्रार्थः अत्र आश्रमकर्म इति आश्रमशब्दप्रयोगात् आश्रमकर्मणामेव विनियोगः इति अयं पक्षः विद्यार्थकर्मसु आश्रमशब्दप्रयोगः अत्र कोलाहलः कोऽपि नास्ति इदानीं किञ्चिदिव आरभ्यते भवतु पश्यतु कल्पतरौ एवम् उक्तं किमिति न आश्रमधर्माणामेव विद्योपयोगः अन्तराचापि तु तद्दृष्टेः इत्यधिकरणे अनाश्रमि विधुराद्यनुष्ठितकर्मणामपि विद्योपयोगनिरूपणात् तत्र तस्मिन्नेव विहितत्वाच्च आश्रमकर्मापि इति अधिकरणे एव अन्तराचापि तु तद्दृष्टेः इदानीं विधुराः सन्ति विधुराः नाम यस्य भार्या मृता इदानीं सः गृहस्थः नास्ति भार्या मृता चेत् गृहस्थः न भवति सन्यासी अपि नास्ति इदानीं सः अन्तराळावस्थः अत एव अन्तरा इत्युच्यते सन्यासी अपि न भवति गृहस्थोऽपि न भवति अन्तराळे वर्तते तस्य आश्रमकर्मसु अधिकारो न भवति अग्निहोत्रादिकं किमपि कर्तुं न शक्यते किन्तु सन्ध्यावन्दनं जपादिकं कर्तुं प्रभवति एवञ्च तत्कृतं यत् सन्ध्यावन्दनं जपादिकं तदपि विद्यार्थत्वेन उपयुज्यते अन्तराचापि तु तद्दृष्टेः विद्यार्थत्वं दृश्यते इति तत्र सूत्रे शारीरिकसूत्रे उक्तम् अनेन किं ज्ञायते अनाश्रमि कर्मणामपि विद्यार्थत्वम् अस्ति इति ज्ञायते खलु भवतु अत्र पुनः प्रश्नं करोति न च विधुरादीनाम् अनाश्रमिणां प्राग्जन्मानुष्ठित यज्ञाद्युत्पादित विदिषाणां विद्यासाधन श्रवणादौ अधिकार निरूपण मात्र परं तदधिकरणं न तु तदनुष्ठित कर्मणां विद्योपयोग निरूपण परम् इति शङ्क्यम् भवतु अत्र मध्ये आगत्य कश्चन वदति ये विधुराः सन्ति विधुरानुष्ठित कर्माणि विद्यार्थानि भवन्ति इति तत्र सूत्रे नोक्तं तस्य सूत्रस्य तात्पर्यं तन्नास्ति नाम विधुरानुष्ठित कर्मणां विद्यासाधनत्वम् अस्ति इति नार्थः तर्हि किम् इत्युक्तौ इदानीं सः विधुरः किन्तु पूर्वं अस्मिन्नेव जन्मनि अथवा जन्मान्तरे यद्यत् कर्म कृतं तेन कर्मणा तस्य सम्पूर्णा चित्तशुद्धिर्जाता इदानीं सः श्रवणादिषु प्रविष्टः श्रवणादिषु प्रवेशानन्तरं सः विधुरः जातः इदानीं विधुरः सन् सः श्रवणादिकं कर्तुं शक्नोति वा न वा श्रवणादिकं कर्तुम् अधिकारः वर्तते वा न वा तस्य विधुरस्य इति चेत् तस्य विविदिषा उत्पन्ना चित्तशुद्धिर्जाता प्राचीनकर्मवशात् अतः सः विधुरोऽपि श्रवणादिकं कर्तुं प्रभवति इत्येव तत्र सूत्रे उक्तम् विधुरानुष्ठितकर्मणां विद्यासाधनत्वं नोक्तम् इति शङ्का न कर्तव्या इति अवगतं मध्ये कश्चन शङ्कां कृतवान् सा शङ्का अवगता वा तस्य समाधानम् इदानीम् उच्यते भवतु इति शङ्क्यं विद्यानुरूप विशेषानुग्रहश्च इति तदनन्तरसूत्रे तदधिकरणसूत्र तद्भाष्ययोः तदनुष्ठितानां
जपादिरूपवर्णमात्रधर्माणामपि विद्योपयोगस्य कण्ठतः उक्तेः विशेषानुग्रहः तस्य विशेषानुग्रहः वर्तते कः विधुरानुष्ठितकर्मणामपि अस्ति उपयोगः विद्यार्थत्वेन नाम इतरकर्मणामिव विधुरानुष्ठितकर्मणामपि विद्यार्थानि भवन्ति इति तत्र कण्ठतः एव उक्तत्वात् लक्षणादिकं न कल्पनीयम् विहितत्वाच्च आश्रमकर्मापि इति सूत्रे आश्रमकर्मपदस्य वर्णधर्माणामपि उपलक्षणत्वात् इत्यभिप्रायेण उक्तम् विहितत्वाच्च आश्रमकर्मापि इति सूत्रे आश्रमकर्मणामेव उपयोगः इत्यभिप्रायेण नोक्तं तत्र केवलं परिचयार्थम् एवञ्च आश्रमिकर्मणाम् अनाश्रमिकर्मणाम् उभयेषामपि विद्यार्थत्वं वर्तते एव जपादीनामपि विद्यार्थत्वं वर्तते आश्रमधर्म व्यतिरिक्तानामपि अस्ति विद्योपयोगः किन्तु नित्यानामेव तेषां हि फलं दुरितक्षयं विद्या अपेक्षते न काम्यानां फलं स्वर्गादि अवगतम् इदं बुद्धौ स्थापयतु यः अस्यैव विचारः श्वः अनुवर्तते अयमेव विचारः श्वः अनुवर्तते किम् इत्युक्तौ आश्रमिकर्मणामेव विद्योपयोगः इति नास्ति अनाश्रमिकर्मणां नाम आश्रमधर्माः ये सन्ति आश्रमधर्मव्यतिरिक्तधर्माणामपि विद्योपयोगः वर्तते किन्तु नित्यानामेव कर्मणाम् इति नियमः कर्तव्यः तत्र नित्यानामेव कर्मणां विद्यासाधनत्वं काम्यकर्मणां विद्यासाधनत्वं नास्ति कुतः नास्ति नित्यानां कर्मणां यत् फलमस्ति दुरितक्षयः तं दुरितक्षयं विद्या अपेक्षते दुरितक्षये सत्येव विद्योत्पत्तिः भवति काम्यकर्मणां यत् फलं वर्तते स्वर्गादिकं तद् विद्योपयोगि न भवति स्वर्गे सत्येव विद्या उत्पद्यते ज्ञानम् उत्पद्यते इति नास्ति खलु नियमः यदि काम्यफलम् उत्पद्यते स्वर्गादिकम् उत्पद्यते तर्हि भोगलालसता आगच्छति इतोपि प्रतिबन्धकादिकम् आगच्छति अतः तत्र किं भवति नित्यानामेव कर्मणां विद्यासाधनत्वं काम्यानां कर्मणां विद्यासाधनत्वं नास्ति अस्ति खलु तत्र नित्यनैमित्तिककाम्यकर्माणि इति कर्माणि त्रिविधानि तत्र नित्यानां नैमित्तिकानामपि कर्मणां विद्यासाधनत्वं भवतु अस्य तु परं नाम काम्यकर्मणां परं मोक्षसाधनत्वं नाम विद्यासाधनत्वं नास्ति तत्र यथा प्रकृतौ क्लुप्तोपकारकाणाम् अङ्गानाम् अतिदेशे सति न प्राकृतोपकारातिरिक्त उपकारकल्पनम् एवं ज्ञाने विनियुक्तानां यज्ञादीनां नित्यक्लुप्त फलपाक्षयातिरेकेण न नित्यकाम्य साधारण विद्योपयोग्युपकारकल्पनम् इति भवतु अयं प्रकृतियागः विकृतियागः इति कदाचित् श्रुतं वा ज्ञायते वा आचार्य ज्ञायते इदानीं तत्रस्थम् एकम् उदाहरणम् अत्र स्वीकृतवान् किमिति इदानीं प्रकृतियागाः केचन सन्ति विकृतियागाः भवन्ति तत्र प्रकृतिवद् विकृतिः कर्तव्या इति अतिदेशेन किं भवति प्रकृतौ विद्यमानानां सर्वेषामपि कर्मणाम् अतिदेशः भवति नाम अङ्गानां प्रकृतौ अङ्गजातं यद्यद् वर्तते तत्सर्वमपि विकृतियागे आगच्छति इदं ज्ञायते खलु इदानीम् अयं विषयः अवगम्यते खलु इदानीम् अत्र किमस्ति इदानीं प्रकृतौ अङ्गजातं यद्वर्तते तत् प्रकृतौ यादृशम् उपकारं तस्य वर्तते स एव उपकारः अत्रापि नाम एवं स्वीकरोतु प्रकृतौ अवहननम् इति एकः अङ्गः वर्तते उदाहरणत्वेन केवलं वदामि प्रकृतौ अवहननम् इति एकम् अङ्गं वर्तते तत्र अवहननस्य किं फलम् इत्युक्तौ तुषविमोकद्वारा धान्यादिनिष्पत्तिः तदनन्तरं तेन धान्येन तत्करणं किं पुरोडाशः क्रियते इति परम्परया अवहननस्य यः उपकारः वर्तते प्रकृतेपि नाम प्रकृतौ अवहननस्य यः उपकारः स एव उपकारः
अत्रापि वर्तते, विकृतावपि वर्तते। तदतिरेकेण उपकारान्तरं किमपि न भवति, उपकारान्तरं न कल्प्यते। तत्र यथा अवहननस्य तुषविमोकः उपयोगः, अवहननस्य फलं, विकृतावपि तदेव फलम्, अतिरिक्तं फलं न कल्प्यते इति प्रकृतिविकृतियागस्थले वर्तते। उदाहरणत्वेन अवहननम् इत्युक्तवान् केवलं। सर्वेषामपि इदानीं प्रयाजादिकं तत्र यादृशम् अपूर्वं जनयिष्यति तादृशमेव अपूर्वं जनयिष्यति विकृतियागेऽपि। एवञ्च प्रकृतौ अङ्गजातस्य यः उपकारः स एव उपकारः विकृतावपि। इदानीं सद्यः किमस्ति, नित्यकर्मणां विद्यां मनसि निधाय यः नित्यं कर्म करोति तस्य फलं किं? दुरितक्षयः खलु। पूर्वमेव अस्माभिः चिन्तितं, यः विद्यां मनसि अस्थापयित्वा, मोक्षफलं मनसि अस्थापयित्वा केवलं मम कर्तव्यमिदम् इति नित्यं कर्म करोति, तदा किं भवति? दुरितक्षयः भवति। तद्वदेव यः ज्ञानं मनसि निधाय ज्ञानं मे भवतु इति कामनया ज्ञानार्थत्वेन ज्ञानोद्देशेन यः नित्यं कर्म करोति तस्यापि तदेव पूर्वोक्तमेव फलं वक्तव्यं, दुरितक्षयः। अवगतं? यथा प्रकृतौ अङ्गजातस्य यः उपकारः स एव उपकारः विकृतावपि इति यथा, तद्वत् ज्ञानम् अनुद्दिश्य कृतानां नित्यकर्मणां यः उपकारः दुरितक्षयः स एव उपकारः ज्ञानोद्देशेन कृतानामपि नित्यानां कर्मणां वक्तव्यम् इति नित्यकर्मविषये सम्भवति। काम्यकर्मविषये तु काम्यानां कर्मणां ज्ञानम् अनुद्दिश्य कृतानां किं फलं? स्वर्गः फलम्। इदानीं ज्ञानोद्देशेन कृतानां काम्यकर्मणां तदेव फलमिति वक्तव्यं, किन्तु तदेव स्वर्ग एव फलमिति वक्तुं न शक्यते। भवतु फलान्तरकल्पनं क्रियते इत्युक्तौ गौरवं। प्रकृतिविकृतिस्थले यथा स एव उपकारः इति कल्पितः तद्वत् प्रकृतेऽपि स एव उपकारः इति कल्पनीयः। तथा सति दुरितक्षय साधनं यन् नित्यं कर्म वर्तते, नित्यं नैमित्तिकं वा, तस्यैव विद्यार्थत्वं सम्भवति। काम्यकर्मणां विद्यार्थत्वं न सम्भवति, तस्य दुरितक्षय हेतुत्वाभावात् इति। अवगतम्? अयं दृष्टान्तपूर्वकं यः विषयः उक्तः सः अवगतो वा? आमाचार्य। सन्देहः वर्तते चेत् पृच्छतु। अवगतं वा? भवतु। आमाचार्य। अवगतं चेत् अत्र स्थापयामः। अस्यैव नाम अमुमेव विचारं स्वीकृत्य संक्षेपशारीरकपक्षः अग्रे गच्छति। नाम नित्यानामिव काम्यानामपि कर्मणां विद्यार्थत्वं वर्तते इति तेषां निरूपणम्। अयं विचारः अग्रे आगच्छति, श्वः पश्यामः। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपां तां शारदां प्रणमामि।